लिखितानां शिक्षणम्। क उच्चारणशिक्षणं, ख गद्यशिक्षणं, ग पद्यशिक्षणं, छ रचनाशिक्षणं, ज अनुवादशिक्षणं, घ नाटकशिक्षणम्, उपाख्यानशिक्षणं, च व्याकरणशिक्षणं, क उच्चारणशिक्षणम्। संस्कृतभाषाशिक्षणे पठन-पाठनयोः उच्चारणस्य महत्त्वमत्यधिकं विद्यते। मुखावयवानां माध्यमेन यः ध्वनिः स्पष्टरूपेण ध्वनितः भवते, तत् उच्चारणं कथ्यते। पठन-पाठनयोः उच्चारणदोपादेव वाचने लेखने च दोषाः भवन्ति। मौखिक अभिव्यक्तिभाषा शिक्षणस्य आधारशिला वर्तते। अभिव्यक्तिः सामान्यतः द्विविधा भवति। एकं मौखिक अभिव्यक्तिः, द्वे व्यक्तिश्चेते। संस्कृतज्ञानां दृष्टिकोणे शुद्धोच्चारणस्य महिमा खल्वेवं प्रतिपद्यते। यद्यपि बहुनादिशे तथापि पठपुत्र व्याकरणं। स्वजनः श्वजनो सकलं शकलं सकृच्छकृत्। सकारस्य शकारत्वेनोच्चारणे यमनर्थः संभवति स अत्र प्रदर्शितः। अशुद्धोच्चारणम् अल्पज्ञतायाः, अयोग्यतायाः, असभ्यतायाश्च परिचायकं भवति। अतः बाल्यावस्थायामेव शुद्धोच्चारणस्य प्रशिक्षणम् आवश्यकं भवति। पाणिनीयशिक्षा इत्यस्मिन् ग्रन्थे शुद्धोच्चारणस्य महतां निम्नश्लोकमाध्यमेन प्रस्तुतम्। मन्त्रोहीनः स्वरतो वर्णतो वा मिथ्या प्रयुक्तो न तदर्थमाह। स वाग्वजो यजमानं हिनस्ते यथेन्द्रशत्रुः स्वरतः अपराधात्। यदि स्वरं वर्णं वा विकृतं कृत्वा कस्यापि मन्त्रस्य अशुद्धोच्चारणं क्रियते तदा सा अशुद्धा वाणी कार्यसिद्धि अर्थकृतं यज्ञं स्वयं यजमानं तथैव नश्यते यथैव स्वरं विकृतकरणे इन्द्रस्य शत्रुः वृत्रासुरः मारितम्। क मौखिक अभिव्यक्तये निम्नलिखिताविन्दवीक्षितात्। क शब्दोच्चारणं, ख अक्षराभिव्यक्तिः, ग मतिः, ङ विरामः, च उचितवाचनमुद्रा, छ सुस्वरता, ज उचितध्यान। ख अभिव्यक्तिसमये वाचन अन्तर्गताः प्रायशः 14 दोषाः साम्भात्यानेके निम्नाङ्किताः सन्ति। एकं पठनकाले शङ्कितत्वं, द्वे भयभीतत्वं, त्रीणि दृष्टपठनं, चत्वारि क्रन्दितपठनं, पञ्च अस्पष्टपठनं, षट् सानुनास्यपठनं, सप्त श्रुतिकटुपठनं, अष्ट मूर्धन्यपठनं, नव स्वरराहित्यम्, एकं शून्यं नीरसपठनं, एकम् एकं बलाघातवैषम्यम्, एकं द्वे व्याकुलता, एकं त्रीणि व्यामिश्रम् अस्पष्टपठनम्, एकं चत्वारि अतालव्यमेव पठनं। महर्षिणा पाणिनिनोक्तं यच्छुद्धतापूर्वकं वर्णानाम् उच्चारणे निहलोके समानस्तु पुरोभवत्येव ब्रह्मलोके अपि तावत् प्रतिष्ठा प्रतिपद्यते। एवं वर्णाः प्रयोक्तव्या न च पीडिताः। सम्यग्वर्णप्रयोगेण ब्रह्मलोके महीयते। त्रीणि एकं सुतीर्थादागतं व्यक्तं स्वाध्यायं सुव्यवस्थितं सुस्वरेण सुवक्त्रेण प्रयुक्तं ब्रह्म राजते। पञ्च एकं ग अशुद्धोच्चारणस्य कारणानि हि। एकम् अज्ञानं स्थानप्रयत्नानुसारं वर्णानाम् उच्चारणस्य उचितं स्वरूपं बालकाः न जानन्ति। छात्राः श, स, प इत्येतेषां वर्णानाम् उच्चारणभेदं न जानन्ति। एवमेव बव, रे र, इ ए, न इत्येषां वर्णानामुच्चारणे दोषं कुर्वन्ति। अनेके छात्राः अज्ञानतावशादपि अशुद्धम् उच्चारयन्ते। द्वे प्रयत्नलाघवम् उच्चारणे परिश्रममसहमानाः बालकाः अशुद्धोच्चारणं कुर्वन्ति। यथा ब्राह्मणः बरामनः, रवीन्द्रः रविन्दरः, रघुवंशः रघुवंशः, प्रसादः परसादः इत्यादयः। त्रीणि भ्रमः केषाञ्चित् भ्रमात् प्रमादाद्वा वर्णानामुच्चारणमन्यथा कुर्वन्ति। यथा काकः कागः, प्रेमचन्द्रः प्रेमचन्दः, ज्ञानं ज्ञानं, वसन्तः बसन्तः इत्यादयः। चत्वारि प्रादेशिकभाषाप्रभावः भारतस्य विभिन्नेषु प्रदेशेषु जनानां विभिन्नाः उच्चारणप्रकाराः संस्कृतस्योच्चारणं दूषयन्ति। यथा कृष्णः कृष्णः, धनं धनम्, उत्सवः उत्सवः, सिंह सिंह, पुरुष पुरुष, परमात्मा परमात्मा, मेघ मेघ, शिक्षा शिक्षाः, शक्यते शक्यते इत्यादयः। पञ्च भाव अतिरेकः कदाचित् भावाविषये प्रेमक्रोधशोकादीनाम् अतिरेकादपि छात्रा अशुद्धम् उच्चारयन्ति। यथा गच्छतु स्थाने गच्छतु, आनयन्तु स्थाने आनतु। षट् अनवधानम् उच्चारणसम्बद्धा अनेका अशुद्धयस्तावद् अनवधानात् प्रमादाद्वा प्रभवन्ति। प्रायशः अनवधानमुच्यमानाः कठिनशब्दाः स्खलितोच्चारिता भवन्ति। यथा किंकर्तव्यविमूढ इति वक्तव्ये किंकर्तव्यविमूढः, स्थाने इति स्थाने, स्नान इति अस्नान इत्याद्युच्चारणम्। सप्त अध्यापकद्वारा शुद्धोच्चारणम् अध्यापकाः एवं बालकानाम् आदर्शरूपाः भवन्ति। छात्रश्च अनुकरणात्मकप्रवृत्तिवशादधिकतरम् अनुकरणं स्वशिक्षकाणामेव कुर्वन्ति।
अध्यापकस्यैव उच्चारणं यदि अशुद्धं भवति तर्हि आदशः अनुकाराश्छात्रा अपि अशुद्धमुच्चारयितुं प्रवर्तन्ते। यथा सुयशः स्थाने श्रूयसः, स्वागतं स्थाने स्वागतम्। 8. मनोवैज्ञानिककारणं बालकेषु भय संकोच भावनाग्रन्थे प्रभृतिभिः मनोवैज्ञानिककारणैरपि उच्चारणसम्बन्धिन्यः अशुद्धयः समापतन्ते, अर्थात् कैश्चिन्मनोवैज्ञानिककारणैः भाषणप्रवाहे अव्यवस्था उत्पद्यते, यया उच्चारणमशुद्धतामधिगच्छते। 9. अन्यकारणानि महर्षिपाणिना अपि अशुद्धोच्चारणस्य नैकानि कारणानि परिगणितानि सन्ति, तद्यथा उपांशुदष्टं त्वरितं निरस्तं, विलम्बितं गद्गदितं प्रगीतं, निष्पीडितं ग्रस्तपदाक्षरं च, वदेन दीनं न तु सानुनास्यम्। 3. 5. संस्कृतभाषायामक्षरध्वनयोः हि विनिश्चिताः सन्ति, तदुच्चारणस्थानायपि च सुनिश्चितानि वर्तते। अशुद्धिध्वन्युच्चारणात् शब्दोच्चारणमपि अशुद्धिं प्राप्नोति। कर्हिचित् उदात्तानुदात्तस्वरितानां ह्रस्वदीर्घादीनाञ्चोच्चारणे भ्रमवशात् तथाविधा अशुद्धयो जायते। घ उच्चारणशिक्षायाः उद्देश्यानि। 1. परिष्कृतपरिनिष्ठितसंस्कृतेन हेतुशब्दोच्चारणस्य शिक्षाप्रदानकरणम् उच्चारणशिक्षायाः उद्देश्यं वर्तते। 2. संस्कृतं संश्लिष्टभापा वर्तते। अत्र संस्कृते सन्धिनिष्ठानि समासनिष्ठानि च पदानि बहुमात्रासु मिलन्ते, अतः शुद्धोच्चारणमाध्यमेन एतान् शब्दान् अवबोधे सरलता जायते। 3. शुद्धोच्चारणस्य शिक्षया छात्रान् पदार्थावबोधने सौविध्यं मिलते। 4. शुद्धोच्चारणेन वर्णोच्चारणस्य भाषापरिमार्जनस्य मार्गप्रशस्तं भवति। 5. संस्कृतम् अनेकानां भारतीय आर्यभाषाणां जननी वर्तते, अतः संस्कृतं शुद्धोच्चारणे अन्यानां भाषाणां शब्दानाम् अवबोधने सौविध्यं प्राप्नोति। न उच्चारणशोधनस्य उपायाः। 1. क्रियापदस्य शुद्धि अर्थं कार्यं कृत्वा प्रदर्शनम्। 2. प्रत्यक्षवस्तुं दर्शयित्वा शुद्धोच्चारणं कारणीयम्। 3. विशेषणपदानां शुद्धि अर्थं तत्सदृशैः अन्यैः वर्णैः सह तेषां शब्दानाम् उच्चारणं कारयेत्। 4. अध्यापकेन पुनः पुनः अभ्यासेन शुद्धोच्चारणं कारयेत्। 5. अभ्यासकार्यं दत्वा संशोधनकरणम्। 6. दृश्यश्रव्यसामग्रीमाध्यमेन शुद्धध्वनीनां बालकानां समक्षे प्रस्तुतीकरणम्। 7. शुद्धोच्चारणार्थं प्रतियोगितायाः आयोजनं करणम्। च उच्चारणशिक्षणविधयः। स्वराणां, व्यञ्जनानाम्, अनुनासिकवर्णानां, संयुक्ताक्षराणां च उच्चारणे सम्भवतां दोषाणां निवारणाय संस्कृताध्यापकः अवश्यं प्रयतेत। छात्राणां श्रवणेन्द्रियस्य, जिह्वायाः स्वरयन्त्रस्य वा दोषश्चेत् विशेषरूपेण निवारयेत्। शिक्षकस्योच्चारणं शुद्धं, स्पष्टं, अनुकरणयोग्यं च भवेत्। दृश्यश्रव्यादिनवीनयन्त्राणामुपयोगः दोषपरिहारे सहायकः स्यात्। केचन विधयः प्रस्तूयन्ते, यथा 1. अनुकरणविधिः संस्कृताध्यापकः वर्णानां, शब्दानां च शुद्धोच्चारणं बोधयेत्। बालकाः शिक्षकस्योच्चारणम् अनुकृत्य शुद्धोच्चारणं शिक्षन्ते। 2. आवृत्तिविधिः क्लिष्टयनां वर्णानां शब्दानां च पुनः पुनरावर्तनेन उच्चारणाभ्यासः कर्तव्यः। 3. अवरोधविधिः शीघ्रतामवरुध्य मन्दगत्या शुद्धोच्चारणं सम्पादनीयम्। शीघ्रभापणे वाचने च अशुद्धम् उच्चरन्ते। 4. पूर्णताविधिः सम्पूर्णवाक्यस्य स्पष्टमुच्चारणं ज्ञापनीयम्। अध्यापके छात्रान् मात्रा गतिविरामः बलं स्वराघातः इत्यादीनामुच्चारणतत्त्वानां परिचयं दद्यात्। सन्धिविच्छेदेन समस्तपदे पृथक्पदानां परिचयेन च उच्चारणं स्पष्टीकर्तव्यम्। दीर्घवाक्येषु अर्थानुसारं विरामेन शुद्धोच्चारणं सम्पादनीयम्। संस्कृताध्यापकः छात्राणां लजां, भयं च निवार्य स्नेहेन, सहानुभूत्या च उच्चारणं शिक्षयेत्।